सर्वेभ्यो नमो नमः। मम नाम भारती अस्ति। मम विषय महाकवि कालिदास संस्कृत साहित्यस्य शिरोमणि कवि अस्ति। कालिदास जन्मस्थानं कश्मीरा वा भूमिर्वा राज्यस्थानं वा उज्जयिनी वेति वक्तुं न शक्यते। कालिदासस्य समये विक्रमादित्य कालस्य प्रथम शताब्दी ईशा पूर्व मन्यते। कालिदासस्य प्रमुख नाम कविकुलगुरुः सरस्वत्याः वरदपुत्रः मन्यते। कालिदासपत्न्याः नाम विद्योत्तमा अस्ति। महाकवि विक्रमादित्य बभूते राज्यसभायां नवरत्नेषु मुख्यतमः आसीत्। महाकवेः काव्येषु भाषायां रमणीयं भावना गाम्भीर्यं छन्दसामोचितं प्राकृतिकदृश्यानां सजीवचित्रणं वर्णनम् अस्ति। अतः केनचित् कविना उक्तं पुरा कवीनां गणनाप्रसङ्गे कनिष्ठकाधिष्ठकालिदासः। महाकवि कालिदास सप्त प्रमुखरचनाः सन्ति। अस्य प्रमुखरचनाः ग्रन्थेषु मध्यग्रन्थेषु चत्वारि काव्यानि सन्ति। त्रीणि नाटकानि सन्ति। चत्वारः काव्यानि रघुवंशं कुमारसम्भवम् एते द्वे महाकाव्योः सन्ति। ऋतुसंहारं मेघदूतं द्वे खण्डकाव्याः सन्ति। त्रीणि नाटकानि मालविकाग्निमित्रं विक्रमोर्वशीयम् अभिज्ञानशाकुन्तलम्। खण्डकाव्ये रघुवंशं महाकाव्ये अस्य ग्रन्थस्य रचयिता कालिदासः अस्ति। अस्य ग्रन्थस्य एकोनविंशतिः सर्गाः सन्ति। अस्य ग्रन्थस्य नायकः दिलीपः राजा दिलीपः अस्ति। नायिका सुदक्षिणा अस्ति। राजा दिलीपस्य कुलगुरुः नाम वसिष्ठः अस्ति। कालिदास रघुवंशम् अस्य ग्रन्थस्य मुख्यरसशृङ्गारः। शृङ्गाररसः आधारग्रन्थः रामायणं वर्तते। राजा दिलीपः गुणवान् बुद्धिमान् धनवान् व्यक्तिः आसीत्। सः धर्मपरायणः आसीत्। महाकवि रघुवंशं प्रथमश्लोके वागर्थः विवसंपृक्तौ वागर्थः प्रतिपत्तेः जगतः पितरौ वन्दे पार्वती परमेश्वरौ। रघुवंशं प्रथमश्लोके शिवपार्वत्याः नमस्कारं करोति। कुमारसम्भवं सप्त सर्गाः सन्ति। अस्य ग्रन्थस्य शिवपार्वत्याः विवाहः कार्तिके च तारकासुराय वधं कथायां वर्तते। कुमारसम्भवे नायकः शिवः नायिका पार्वती अस्ति। कुमारसम्भव प्रथम सर्गे हिमालयपर्वतं वर्णनम् अस्ति। अस्तुरस्यानां दिशि देवतानां हिमालयानां नगाधिराजः। पूर्वापरौ तोयानिधिः वगायः स्थितपृथिव्या इव मानदण्डः। खण्डकाव्ये मेघदूतं द्वे सर्गाः सन्ति। पूर्वमेघ उत्तरमेघः। मेघदूतं कालिदासस्य अत्यधिकं लोकप्रियं गीतिकाव्यम् अस्ति। अस्य ग्रन्थस्य नायकः यक्षः नायिका यक्षिणी अस्ति। पूर्वमेघदूते रामगिरिस्थानात् आरभ्य अलकानगरीं यावत् विविधस्थानानां भव्यं चित्रणं विद्यते। उत्तरमेघदूते यक्षस्य सन्देशस्य तस्य विरहविधुरायाः भार्यायाः च मर्मस्फुटवर्णनम् उपलभ्यते। मेघदूतं विरहविगलितहृदयस्य कारुणिकं क्रन्दनम् अस्ति। मेघदूतस्य प्रधानरसः विप्रलम्बशृङ्गारः अस्ति। मेघदूते मन्दक्रान्ताः छन्दप्रयोगः अस्ति। ऋतुसंहारं षट्सर्गाः सन्ति। 140 श्लोकाः सन्ति। अस्य महाखण्डकाव्यः ऋतूनां वर्णनम् अस्ति। ग्रीष्म वर्षा शरद हेमन्त शिशिर च वसन्त षट् ऋतूनां वर्णनम् अस्ति। प्रत्येक सर्गे ऋतुवर्णनम् अस्ति। कालिदासस्य शृङ्गारभावना प्रमुखा अस्ति। नाटकम् अभिज्ञानशाकुन्तलं कालिदासस्य विश्वविख्यातः नाटकः अस्ति। अस्मिन् अङ्के दुष्यन्तशकुन्तला विवाहस्य कथा
अस्ति। अस्मिन् ग्रन्थे 7 अङ्काः सन्ति। अस्य ग्रन्थस्य प्रधानरसं शृङ्गारः अस्ति। अभिज्ञानशाकुन्तलं सर्वप्रथमम् आङ्ग्लभाषायाः अनुवादः विलियम् जोन्स् क्रियते। अस्य ग्रन्थस्य नायकः दुष्यन्तः, नायिका शकुन्तला अस्ति। मालविका अभिज्ञानशाकुन्तले 4थे अङ्के शकुन्तला यदा कण्वाश्रमं त्यक्त्वा पतिगृहं प्रयायति तदा तस्य वियोगे मृगाः च्वर्णं विस्मरन्ति। मयूरस्तस्याः शोके नृत्यं त्यजन्ति अस्ति। अभिज्ञानशाकुन्तलं कालिदासस्य सर्वश्रेष्ठं नाटकम् अस्ति। मालविका अग्निमित्रम् अस्मात् ग्रन्थात् 5 अङ्काः सन्ति। अस्य ग्रन्थस्य नायकः अग्निमित्रं, नायिका मालविका अस्ति। अस्य ग्रन्थस्य विदूषकः गौतमः वर्तते। प्रमुखरसशृङ्गारः अस्ति। मालविका अग्निमित्रं कालिदासः प्रारम्भिककृतिः अस्ति। विक्रमोर्वशीयम् अस्मात् ग्रन्थात् 5 अङ्कस्य त्रोटकं सन्ति। अस्य ग्रन्थस्य नायकः पूर्वा, नायिका उर्वशी अस्ति। राजा पूर्वा उर्वशी प्रेम तथा तस्मिन् विवाहस्य वर्णनम् अस्ति। महाकविः कालिदासः वैदेशिकः कालिदासं द्वितीयं शेक्स्पीरियं मन्यते। इति उक्त्वा अहं विरमामि। धन्यवादः।